राष्ट्रपतिपदासीना द्रौपदी मुर्मु अस्ति तेलंगाना यात्रायां राष्ट्रपति निलयम् इत्यत्र अनेकासां विकासपरियोजनानां कुर्यात् शुभारम्भम्। पश्चिमबंगाल राजस्थान तेलंगाना राज्यानां 6 दिवसीय यात्रायाम् अस्ति राष्ट्रपतिः। चंडीगढ़म् अद्य उपायनरूपेण प्राप्नुयात् अनेकाः विकासपरियोजनाः। केन्द्रीय गृहमंत्री अमित शाहः प्रायः 32,300 कोटि रूप्यकात्मिकाः परियोजनाः राष्ट्राय समर्पयेत्। खेलो इंडिया इत्येतासां क्रीडानां 6ठं संस्करणं जनवरी मासस्य 19 दिनाङ्कात् 31 यावत् चेन्नई-नगरे भवेत्। केन्द्रीय खेलमंत्री अनुराग ठाकुरः अद्य कार्यक्रमसम्बद्धानि वस्त्रगीतादीनि उद्घाटयेत्। चेक् गणराज्यस्य राजधान्यां प्राग् इत्यत्र चार्ल्स विश्वविद्यालये गोलिकाप्रहारः। प्रायः 14 जनाः मृताः, अनेके च व्रणिताः। आरक्षिभिः आक्रमणकर्ता मारितः। भारतीय क्रिकेट दलेन दक्षिणाफ्रीकादेशे कृतम् उत्कृष्टं प्रदर्शनं। तिसॄणां स्पर्धानां शृङ्खलामपि 2-1 इत्यङ्कैः विजितवत् भारतम्। द्वितीयवारम् आयोजकदलं तेषां स्थले एव पराजितम्। सञ्जू सैम्सन् इत्यनेन निर्मितम् एकदिवसीय क्रीडायां प्रथमं शतकम्। अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः तेलंगाना यात्रायाम् अस्ति। राष्ट्रपतिः अद्य गणमान्यजनैः, प्रमुखनागरिकैः, शिक्षाविद्भिः सह च राष्ट्रपति निलयम् इत्यत्र एकस्मिन् कार्यक्रमे भागग्रहणं करोति। इतः पूर्वं ह्यः सा राष्ट्रपतिनिलयम् इत्यत्र विभिन्नपरियोजनानाम् उद्घाटनं कृतवती। राष्ट्रपतिः दिसम्बर मासस्य 23 दिनाङ्के राजस्थानस्य पोखरणस्थाने गोलिकावर्षणाभ्यासम् अपि द्रक्ष्यति। गतदिवसे लोकसभायाः कार्याचरणम् अनिश्चितकालाय स्थगितं कृतम्। दिसम्बर मासस्य 4 दिनाङ्के संसदः शीतकालिकसत्रम् आरब्धम् आसीत्। एतस्मिन् सत्रे 14 अभवन्, येषु भारतीयन्यायसंहिता, दूरसञ्चारविधेयकं समेत्य 18 विधेयकानि पारितङ्गतानि। लोकसभायाः शीतकालिकसत्रस्य उत्पादकता प्रायः प्रतिशतं 74 आसीत्। सदने कार्याचरणे सहयोगाय अध्यक्षः ओम बिड़लाः सांसदेभ्यः आभारं प्रकटितवान्। केन्द्रीय गृहमंत्री अमित शाहः अद्य कुरुक्षेत्र चंडीगढयोः यात्रायै गच्छेत्। अमित शाहः कुरुक्षेत्रे गीता जयन्ती समारोहे भागग्रहणं कुर्यात्। ततः च सः विमानेन चंडीगढं यास्यति। तस्य विमानम् अपराह्ने 14:15 चंडीगढस्य राजेन्द्र उद्याने अवतरिष्यति। गृहमंत्री अमित शाहः चंडीगढे अनेकासां परियोजनानाम् उद्घाटनं कुर्यात्। ततः हरियाणा राज्यस्य नेतृभिः सह संवादं च कुर्यात्। गृहमंत्री अमित शाहः गतदिने राज्यसभायां 23-उत्तर-2000 भारतीय न्यायसंहिता, भारतीय नागरिकसुरक्षा संहिता, भारतीय साक्ष्य विधेयक इत्येतानि चर्चार्थं पारितं कर्तुं च प्रस्तापितवान् आसीत्। भारतीय न्यायसंहितामालक्ष्य गृहमंत्री उक्तवान् यत् एतद् विधेयकं परतन्त्रतायाः मानसिकताम् अपाकर्तुं मोदीप्रशासनस्य सङ्कल्पांशः अस्ति। सः उक्तवान् पूर्वतन न्यायव्यवस्थाः आङ्ग्लजनैः निर्मिताः आसन्। अधुना अस्माकं देशे भारतीय न्यायव्यवस्था भविष्यति। मान्यवर, ये जो कानून थे, ये कानून एक शासक ने, विदेशी शासक ने अपने शासन को बनाए रखने के लिए बनाए हुए कानून थे। एक गुलाम प्रजा को गवर्न करने के लिए बनाए हुए कानून थे। और इसकी जगह अब ये जो कानून आ रहे हैं वो हमारी संविधान की मूल 3 चीजें, व्यक्ति की स्वतंत्रता, मानव के अधिकार और सबके साथ समान व्यवहार, ये 3 सिद्धांतों के आधार पर बनाए जा रहे कानून है। ये इसका मूल परिवर्तन है जो कुछ लोग पहचान नहीं पाए।
समाचारपत्रपत्रिकाणां पञ्जीकरणप्रक्रियां सरलीकर्तुं समाचारपत्रपत्रिकापञ्जीकरणविधेयकं लोकसभायां पारितम् अभवत्। एतस्मिन् विधेयके केन्द्रीयमन्त्री अनुरागसिंहठाकुरः उक्तवान् यत् एतत् विधेयकं परतन्त्रस्य मानसिकतां समापयति। सः उक्तवान् यत् अधुना मासद्वयाभ्यन्तरे एव RNI इत्यस्मिन् पत्रपत्रिकाणां पञ्जीकरणं भवितुं शक्यते। पिछले 10 वर्षों में पुराने संसद भवन हो या नया संसद भवन, इनमें गुलामी की मानसिकता से बाहर निकलकर नए भारत के लिए नए कानून बनाने का जो शानदार काम हुआ है, सबसे पहले तो मैं प्रधानमंत्री मोदी जी को उसके लिए धन्यवाद देना चाहता हूं और आभार प्रकट करना चाहता हूं सभी माननीय सांसदों का। उसी दिशा में आज मैं भी आप सबके सामने प्रेस एंड रजिस्ट्रेशन ऑफ पीरियोडिकल्स बिल 2023 को लेकर आया हूं। ये बिल भी गुलामी की मानसिकता से बाहर निकलकर नए भारत के लिए एक नया कानून लाने का कार्य हमने किया है। कोविड संक्रमण विषये स्वास्थ्य मंत्रालयस्य कथनम् अस्ति यत् कोविड संक्रमणात् चिन्तापेक्षया सतर्कताचरणस्य आवश्यकता अस्ति। सम्प्रति यात्रासु प्रतिबन्धः न भविष्यति, मुखावरणम् अपि अनिवार्यं नास्ति। सममेव कोविड सूच्यौषधेः चतुर्थचरणविषये अपि कश्चित् परामर्शः स्वास्थ्यमन्त्रालयपक्षतः प्रख्यापितः नास्ति। यद्यपि विगतपक्षे 23 जनाः मृत्युम् उपगताः, परं ते गभीररोगग्रस्ताः आसन्। श्रीलङ्कायां संस्कृतविषयकं प्रथमम् अन्ताराष्ट्रियं सम्मेलनम् अनतिचिरम् एव आयोजितं गतम्। एतत् सम्मेलनं भिक्षुविश्वविद्यालयस्य भाषा सांस्कृतिक अध्ययन विभागेन कोलम्बो स्थितस्य स्वामी विवेकानंद सांस्कृतिक केन्द्रस्य सहयोगेन आयोजितम्। सम्मेलने श्रीलङ्कादेशीयाः अनुभविनः संस्कृतविद्वांसः, पूर्वकुलपतयः, विविधविश्वविद्यालयेभ्यः प्रमुखाः विद्वांसः सहभागं कृतवन्तः। प्रमुखः विषयः एषः यत् श्रीलङ्कादेशे भारत-जर्मनी-देशाभ्याम् अपि शताधिकैः प्रतिनिधिभिः स्वीयशोधपत्राणि तत्र प्रस्तुतानि। चेक् गणराज्यस्य राजधान्यां प्राग् इत्यत्र एकस्मिन् विश्वविद्यालये गोलिकावर्षणप्रकरणे प्रायः 14 जनानां मृत्युः अभवत्। आक्रमणकर्ता चार्ल्स् विश्वविद्यालये जनेषु गोलिकावर्षणं कृतवान्। अस्यां घटनायां प्रायः 12 अधिकाः जनाः व्रणिताः। आरक्षिभिः आक्रमणकर्ता तत्रैव मारितः। प्रशासनेन विश्वविद्यालयपरिसरे एव स्थातुं जनाः निर्दिष्टाः सन्ति। उपघटनास्थलम् अन्वीक्षणाभियानं प्रचाल्यते। एषा घटना प्राचीननगरस्थे विश्वविद्यालये अभवत्। एतत् हि स्थानम् ऐतिहासिकात् चार्ल्स् ब्रिड्ज् इत्यस्मात् 500 मीटर् मितं दूरमस्ति। अतः अत्र बृहत् संख्यायां पर्यटकाः अपि समायान्ति। खेलो इंडिया इत्येतासां क्रीडानां 6ठं संस्करणं जनवरी मासस्य 19 दिनाङ्कात् 31 दिनं यावत् चेन्नईनगरे आयोक्ष्यते। केन्द्रीयः खेलमन्त्री अनुरागसिंहठाकुरः अद्य कार्यक्रमसम्बद्धानि वस्त्र, गीत, शुभङ्कर इत्यादीनि उद्घाटयेत्। एतस्मिन् कार्यक्रमे चतुरङ्गक्रीडकः विश्वनाथन् आनन्दः, टोक्यो ओलम्पियन् फेन्सर् भवानी देवी, स्क्वैश् क्रीडिका जोश्ना चिन्नप्पा अपि सम्मिलिताः स्युः। भारतीय क्रिकेट् दलेन अस्य वर्षस्य अन्तिमायाः एकदिवसीय श्रृङ्खलायाः अन्तः जयेन सह कृतः। भारतीयदलेन दक्षिणाफ्रीकां विरुध्य तृतीया एकदिवसीया स्पर्धा 78 धावनाङ्कैः विजिता। सममेव दक्षिणाफ्रीकायां भारतीयदलं तिसॄणां स्पर्धानां श्रृङ्खलाम् अपि 2-1 इत्यङ्कैः विजितवत्। अस्यां स्पर्धायाम् आदौ क्रीडयत् भारतीयं दलं 50 कन्दुकक्षेपचक्रेषु 8 स्तोभहानिपुरस्सरं 96-200 धावनाङ्कान् समर्जितवत्। प्रत्युत्तरे दक्षिणाफ्रीकादलं 46 कन्दुकक्षेपचक्रेषु 18-200 धावनाङ्कान् समर्ज्य सर्वेपि क्रीडकाः तत्र क्रीडातः बहिः भूताः।
अधुना पुनरेकवारम् अवलोकयन्तु मुख्यवार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अस्ति तेलंगाना राज्ययात्रायां। राष्ट्रपतिनिलयम् इत्यत्र अनेकासां विकासपरियोजनानां कुर्यात् शुभारम्भम्। पश्चिमबंगाल राजस्थान तेलंगाना राज्यानां 6 दिवसीय यात्रायाम् अस्ति राष्ट्रपतिः। चंडीगढ़म् अद्य उपायनरूपेण प्राप्नुयात् अनेकाः विकासपरियोजनाः। केन्द्रीय गृहमन्त्री अमितशाहः प्रायः 32,300 कोटि रूप्यकात्मिकाः परियोजनाः राष्ट्राय समर्पयेत्। खेलो इंडिया इत्येतासां क्रीडानां 6ठं संस्करणं जनवरी मासस्य 19 दिनाङ्कात् 31 दिनं यावत् चेन्नईनगरे। केन्द्रीयः खेलमन्त्री अनुराग सिंह ठाकुरः अद्य कार्यक्रमसम्बद्धानि वस्त्रगीतादीनि उद्घाटयेत्। चेक् गणराज्यस्य राजधान्यां प्राग् इत्यत्र चार्ल्स विश्वविद्यालये गोलिकाप्रहारः। प्रायः 14 जनाः मृताः, अनेके च व्रणिताः। आरक्षिभिः आक्रमणकर्ता तत्रैव मारितः। भारतीय क्रिकेट दलेन दक्षिणाफ्रीकादेशे कृतम् उत्कृष्टं प्रदर्शनं। तिसॄणां स्पर्धानां शृङ्खलामपि 2-1 इत्यङ्कैः विजितवत् भारतम्। द्वितीयवारम् आयोजकदलं तेषां स्थले एव पराजितम्। सञ्जू सैम्सन् इत्यनेन निर्मितम् एकदिवसीयक्रीडायां प्रथमं शतकम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।